अग्निवर्णां तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्रे त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा प्रोश्च पृथ्वी बहुलान पूर्वे भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुं ननाव दुरितादिपर्षि अग्रे अत्रिवन्मनसा गृणानोऽस्माकं भूत्वभिता तनूना पृतनाजितगुं सहमानमग्निमुग्रगुं हुवेम परमा सदस्ताद् सनः परिषदति दुर्गाणि विश्वा क्षामद्देवो अधिदुरिताच्छिग्रिः प्रत्योषिगमीड्यो अध्वरेषु सनास्त्य होता नव्यत्सत्से स्वाञ्जाग्रे धर्वं विप्रियस्व सोऽभ्यञ्जसो भगमायजत्स्व ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुरा तदं तद्विप्रासो विपन्यवो जागृवागं सत्समिन्धते विष्णोर्यत्परमं पदं सन्त्वासिञ्चामि यजुषा प्रजामायुद्धनं च बृहस्पतिप्रसोदो यजमान इह मार्षद सुजीवो हव्यामरुदः सुजेनागं सुजगं हिन म्यध्वरगं सुजिभ्यः ऋतेन सत्यमृततापायन् सुजन्मान सुजयपानरस्य प्रियं सद द्रविणोदा वीरवती मिषन्नो द्रविणोधारा आसते दीर्घमायुः सविता पश्चाता सविता पुरस्ता सवितो धरात्ता सविता तरात्ता सवितानुस्सवतु सर्वं दानाय चोदय वाचं विष्णुगं सरस्वतीगं सवितारं च वाजनं सोमगुं राजानं वरुणमग्निमन्वारभामहे आदित्यां विष्णुगुं सूर्यं ब्रह्माणं च बृहस्पतिम् इन्द्रावरुणाः सौमनसमुद्रप्तं राजस्पोषं यजमानेषु दत्तं प्रजां पुष्टिं भूतिमस्मासु दत्तं दीर्घायुत्वाय प्रतिरतन्न आयुः भद्रं कर्णे विशृणुयाम देवा भद्रं पश्येम क्षवीर्यजत्राः सर्वानक्षत्रप्रियन्ता सर्वार्षपत्न्यप्रियन्तां सर्वे वेदा प्रियन्तां सुपुण्याहमस्तु शिवमस्तु आयुष्यमस्तु आरोग्यमस्तु अविघ्नमस्तु अचलमैश्वर्यमस्तु यत्पापं दत्तरि